परमेश्वरस्य परमात्मनः आचम्य प्राणानायम्य ओम मया करिष्यमाणः परिवारदेवता सहित श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री श्री ललिता पराभट्टारिका पांचान्निका दीक्षा पूर्वक दिव्या विग्रह पुनः प्रतिष्ठा महोत्सव पूर्वक अस्मिन् आलये नूतन विग्रहाणि सुब्रह्मण्येश्वर स्वामी देवता महालक्ष्मी देवता महासरस्वती देवता नूतन बिंब यंत्र प्रतिष्ठा महोत्सवाख्ये कर्मणि नवीकरण महोत्सवाख्ये कर्मणि कुंभाभिषेक महोत्सवाख्ये कर्मणि अस्मिन् महादेवता प्रीत्यर्थं द्वितीय दिवसे सायंकाल पूजांगत्वेन मूर्ति होम मूल मंत्र होम अंग होम स्पर्श होम कला होम आवाहित सर्वदेवता होम मंत्र होमार्थम अग्नि प्रतिष्ठापनं करिष्ये तदंगा अग्निमथनं करिष्ये तदंगा अरण्याधिष्ठान वैश्वानर पूजांच करिष्ये ओम भूर्भुवस्सुवः अरण्याधिष्ठित वैश्वानराय नमः ध्यायामि ओम भूर्भुवस्सुवः वैश्वानरो अग्निरुद्धेन ओम अरण्यां वैश्वानरमावाहयामि स्थापयामि पूजयामि कर्पूरानंद दिव्यमंगल नीरांजन दीपं अघोरेभ्यो तघोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि कर्पूरानंद दिव्यमंगल नीरांजन दीपं दर्शयामि जय बोलो यज्ञेश्वर भगवान की ओम वैश्वानराय विद्महे लीलाय धीमहि तन्नो अग्निः प्रचोदयात् सुवर्ण दिव्य मंत्रपुष्पं समर्पयामि आत्म प्रदक्षिण नमस्कारादि सर्वोपचार पूज्यान् समर्पयामि अनेन अन्योन्य ब्राह्मण सहायेन आर्त्विक सहायेन करिष्यमाणः इदं वैश्वानर पूजनेन भगवान् सर्वात्मकः सर्वं श्री ललिता पराभट्टारिका देवता सुप्रीता सुप्रसन्ना वरदा भवतु तदंग अग्निमदनं कारयिष्ये తీసుకొని కాస్త మంత్రం చెప్తూ ఉండండి ఓం గణానాన్వా గణపతిం త్వా గణపతిం హవామహే గణపతిం త్వా గణపతిం హవామహే గణపతిం హవామహే గణపతిం హవామహే కవిం హవామహే గణపతిం హవామహే కవిం గణపతిమితి గణపతిం హవామహే కవిం హవామహే కవిం కవీనాం కవిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం ఉపమశ్రవస్తమమిత్యుపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం జ్యేష్ఠరాజం బ్రహ్మణో బ్రహ్మణాం జ్యేష్ఠరాజం బ్రహ్మణः జ్యేష్ఠరాజమితి జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదే ब्रह्मणस्पदे ब्रह्मणो ब्रह्मणस्पदापदे ब्रह्मणो ब्रह्मणस्पदा पद आपदे पद आनो न आपदे पद आनः आनो न आन शृण्वन् शृण्वन् आन शृण्वन् न शृण्वन् शृण्वन्नो न शृण्वन्नोदिभिरोदिभिः शृण्वन्नो न शृण्वन्नोदिभिः शृण्वन्नोदिभिरोदिभिः शृण्वन् शृण्वन्नोदिभिः सीद सीदोदिभिः शृण्वन् शृण्वन्नोदिभिः सीद
ऊतिभिः सीदसीदोतिभिरोतिभिः सीदसादनगुं सादनगुं सीदोतिभिरोतिभिः सीदसादनम् ऊतिभिरित्योतिभिः सीदसादनगुं सादनगुं सीदसीदसादनम् साधनमिति साधनम् शम्भवे शम्भवे नमो नमः शम्भवे तद शम्भवे नमो नमः शम्भवे च शम्भवे च शम्भवे शम्भवे च मयो भवे च शम्भवे शम्भवे च मयो भवे शम्भव इति शम्भवे चमयो भवे मयो भवे च चमयो भवे च चमयो भवे च चमयो भवे च मयो भवे च नमो नमस्तमयो भवे च नमः मयो भव इति मयः भवे नमस्तु नमः शङ्कराय शङ्कराय नमस्तु नमः शङ्कराय नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय शङ्कराय मयस्कराय मयस्कराय च शङ्कराय शङ्कराय मयस्कराय शङ्करालेति शङ्कराय मयस्कराय मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय च मयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः करालेति मयः कराय च नमो नमश्च च नमः शिवाय शिवाय नमश्च च नमः शिवाय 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 नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवधराय शिवधराय च शिवाय शिवाय च शिवधराय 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 च शिवधराय च शिवधराय च शिवधराय च शिवधराय च शिवधराय शिवधराय च नमो नमश्च शिवधराय शिवधराय च नमः शिवधरायेति शिवधराय च नमो नमश्च च नमस्तीर्थ्याय तीर्थ्याय नमश्च च नमस्तीर्थ्याय मणि मेधां मेधां मणि मणि मेधां मणि मणि मेधां मणि मणि मेधां मणि ॐ वैश्वानरो न ऊत्या प्रयातु परावतः रक्षेण वाहसा ऋतावानं वैश्वानरमृतस्य ज्योतिषस्पतिम् वैश्वानरस्य नगुंसनाभ्यो बृहदरिणादेकस्वभस्यया कविः ताक्कृत्या वा पृथिवी भूरिरेतसा पृष्ठो दिवि पृष्ठो अग्निः पृथिव्यां पृष्ठो विश्वा ओषधीना विवेश वैश्वानरः सहसा पृष्ठो अग्निः स नो दिवा सर्षः पातु नक्तम् जगदम्ब विश्वपालिनी माता की हर हर नमः पार्वती पतये भोला शंकर भगवान की अन्नपूर्णा समेत काशी विश्वनाथ भगवान की लक्ष्मी रमण गोविंद यज्ञ भगवान की वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः ಒಳ್ಳೆಗೆ ಭಜನ ವೀರಧಾರಮಣ ಗಿರಿಧಾರಿ ಗೋವಿಂದ ವನಮಾಲಿ ರಾಧಾರಮಣ ಗಿರಿಧಾರಿ ಗೋವಿಂದ ವನಮಾಲಿ ರಾಧಾರಮಣ ಗಿರಿಧಾರಿ ಗೋವಿಂದ ವನಮಾಲಿ ರಾಧಾರಮಣ ಗಿರಿಧಾರಿ ಗೋವಿಂದ ನೀಲಮೇಘ ಸುಂದರ ನಾರಾಯಣ ಗೋವಿಂದ
ಸುಂದರ ನಾರಾಯಣ ಗೋವಿಂದ ನವಣಮಾಳಿ ರಾಧಾರಮಣ ಗಿರಿಧಾರಿ ಗೋವಿಂದ